श्वेनः श्वेताः श्वेताक्षो रूढस्ते रुद्राय पशुपतये करणाय अवलिप्त रुद्र नभो रूपाः पार्जन्याः पयः पृथिव्यां पयोकादेशोपयो दिव्यन्तरिक्षे पयोधाः पयस्वते प्रदिशः सन्तु मह्यम् नमस्ते रुद्रमन्यव उतोतैकवे नमः बाहुभ्यामुतते नमः जाते रुद्रासरोरघोरा पावकासुनेतया नस्तन्वासन्तमया गिरिसन्त विचाकसे जामि कुङ्गिरिसन्त हस्ते विभजसा शिवाङ्गिरिर्दतां कुर्माह्य पुंसे पुरखं जगतशिवेन वचस्त्वागिरि साक्षात् वदामसे यथा नः सर्वमिज्जगत् सुमना असत् अधिवोचदधिवक्ता प्रथमो देव्यो भिखक अहिंसर्वाञ्जं भयंश्चर्वाज्जदातु धान्यो धराचे पराशुभ असोजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः चैनगुंरुद्रा अभितो चतुस्रतः सहस्रशो वैखाकुहेड एमः असोजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदिसन्नदिसन्नुदः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेरुहे अथोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्वमुभयो याश्च ते हस्तैकवः पराता भगवो भपा विजन्धनुः कपतिनो विशल्यो बाणवा उत अनेसन्नस्य जाइकव आभुरस्यानिकन्दरि जाते हेतिर्विभृतमहस्ते बभूवते धनुः तयास्मान् सत्मया परिते धन्वनो हेतिरस्मान् गृह्णतु विस्मतः अतो जयिष्ठुस्तवारे अस्मन्निवेहितम् अवतत्यधनुष्वगुं सहस्राक्षा सते कुदे विसेजसल्यानां मुखा शिवो नः सुमना नमस्त आयुधायाना तथा यद्स्लवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अभकं मान उक्षमितमुतमान उचितं मनो वदेः पितरं मोतमातरं मानः प्रियास्तन्मो रुद्ररीरिकः मानस्तोकेतनय मान आयुकिमानो गोकुमानो अस्मे कुरीरिकः मानस्तोकेतन मान आयुकिमानो अस्मे कुरीरिकः मानस्तोकेतन